विपुलसम्पत्तिप्राप्तिहेतु श्रीदुर्गाष्टोत्तरशतनामस्तोत्रम् श्रीदुर्गायै नमः ईश्वर उवाच शतनाम प्रवक्षामि शृणुष्व कमलानने यस्य प्रसादमात्रेण प्रीता भवेत् सती ॐ सती साध्वी भवप्रीता भवानी भवमोचनी आर्या दुर्गा जयाचार्यनेशूलधारिणी पिनाकिणी चिंत्र चंडघंटा महात मनोबुद्धिहंकार चि्चिताचि सर्वंत्रमयी सत्ता सत्यानंदस्विणी अनंता भाईनी भाव्या सदा गति शाभवी देव माता चिन्तारत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णाज्ञेकवर्णा च पाटला पाटलावती पट्टाम्बरपरिधाना कलमञ्जीररञ्जिनी अमेयविक्रमाक्रूरा सुन्दरी सुरसुन्दरी वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराहि लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेम सर्ववाहनवाहना निशुम्बशुम्बहननि महिषासुरमर्दिनि मधुकैतपहन्त्री च चण्डमुण्डविनाशिनि सर्वासुरविनाशा च सर्वदा नवधादिनि सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकास्त्रश्च धारिणी कुमारी चैककन्या च कैशोरी युवतीयतिः अप्रौढा चैव प्रौढा च रुद्धमाता बलप्रदा महोदरीमुक्तकेशि घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमायाजलोदरी कराली च अनन्ता परमेश्वरि कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी श्रीदुर्गाष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्